Om Jai Sri Mahagam Ganapatiye Namaha. Om Namo Jai Sri Surya Narayana. Today we will try to hear the slokas from the Aditya Hridayam from the sloka number 21 till 24 and learn them. The text of these slokas are given in the description below. तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे नासयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः. ओम नमो जय श्री सूर्यनारायण.